हरि ओम मित्राणि, नमो नमः। सरल संस्कृत शिक्षणे पूर्वस्यां कक्षायां वयं CBSE नेट JRF विषये किञ्चित् ज्ञानं प्राप्तवन्तः। प्रश्नपत्रस्य स्वरूपं किं, प्रश्नपत्राणि कथं भवन्ति इत्यादिकं वयं चर्चितवन्तः। अधुना वयं एकैकं विषयम् अधिकृत्य विस्तृत अध्ययनं कुर्मः। प्रथमं तावत् प्रत्यक्षं ज्योतिषं शास्त्रम् इत्युच्यते खलु, तर्हि ज्योतिषशास्त्रस्य स्थूलपरिचयं प्राप्नुमः। ज्योतिषं शास्त्रं विभागत्रये विभक्तम्। अत्र त्रयः विभागाः भवन्ति, ते के? तर्हि अत्र आगच्छन्तु। सिद्धान्तः, संहिता, होरा इति भागत्रये विभक्तं ज्योतिषं शास्त्रं। तर्हि कः सिद्धान्तः? सिद्धान्तभागे गणितं, मुहूर्तादिकम् एवं कालमानं, ग्रहणादिकम्, अहर्गणः इत्यादि विषयाः अत्र चर्च्यन्ते। तर्हि संहितायां संहिताविषये अत्र प्रासादः इत्युच्यते। प्रासादम् इत्युक्ते गृहम्, अथवा अत्र वास्तु इति वक्तुं शक्यते। अपि च प्राकृतिकविकोपादिकम् अत्र चर्च्यन्ते। तर्हि होराविषये, होराभागे जन्मकालीनग्रहस्थितिम् अधिकृत्य अत्र चिन्तनं प्रचलति। अपि च प्रश्नाः अपि भवन्ति अत्र तात्कालिकग्रहस्थितिम् अधिकृत्य अपि अत्र चिन्तनं प्रचलति। एतावता अत्र विभागत्रयस्य विवरणम् एतावता पर्याप्तम्। अग्रे वयं कुण्डलीम् अधिकृत्य चिन्तनं कुर्मः। मित्राणि, अत्र दक्षिणभारतीयपद्धतेः एकं कुण्डलीं पश्यामः। अत्र कुण्डल्यां द्वादश राशयः भवन्ति। राशीनां गणनं प्रदक्षिणाकारं वर्तते। प्रदक्षिणाकारम् अत्र राशीनां गणनं भवति। कथम्? अत्र मेषराशिः, वृषभराशिः, मिथुनराशिः, कर्कराशिः, सिंहराशिः, कन्याराशिः, तुला एवं वृश्चिकः, धनुः, मकरः, कुम्भः, मीनश्च एवं द्वादश राशयः भवन्ति। तर्हि राशीनाम् अधिपतिः कः? राशीनाम् अधिपतयः के भवन्ति? अत्र पश्यामः। प्रथमं तावत् मेषराशेः अधिपतिः अथवा मेषवृश्चिकयोः समानः अधिपतिः भवति, अतः मेषवृश्चिकयोः कुजः अधिपतिः। एवं वृषभतुलयोः अत्र शुक्रः अधिपतिः भवति। अत्र मिथुना कन्ययोः बुधः अधिपतिः भवति। एवं मीनधनोः गुरुः अधिपतिः भवति। तथैव कर्कराशे अत्र कुम्भमकरयोः शनिः अधिपतिः भवति। एवं कर्कस्य चन्द्रः अधिपतिः, एवं सिंहस्य सूर्यः अधिपतिः भवति। एवं कुण्डल्यां राशीनाम् अधिपतयः भवन्ति। एतत्तु दक्षिणभारतीयपद्धतेः कुण्डलिः। तर्हि उत्तरभारतीयकुण्डली गणनं सर्वत्र समानं भवति। मित्राणि, उत्तरभारतीय पद्धतेः अपि कुण्डलीम् अहं दर्शयामि। मित्राणि, इदानीं भवन्तः पश्यन्तः सन्ति उत्तरभारतीयपद्धतेः कुण्डली। अत्र अप्रदक्षिणाकारं राशीनां गणनं भवति, भवन्तः जानीयुः। अपि च मेषराशिः अत्र वर्तते, इतः गणनं भवति। मेषराशिः, वृषभराशिः, मिथुनं, कर्कः, सिंहः, कन्या, तुला, वृश्चिकः, धनुः, मकरः, कुम्भः, मीनश्च एवं राशीनाम् अधिपतयः यथा पूर्वं यथा मेषराशेः कुजः अधिपतिः, वृषभराशेः शुक्रः अधिपतिः, मिथुनस्य बुधः, कर्कस्य चन्द्रः, सिंहस्य सूर्यः, कन्या राशेः अधिपतिः भवति बुधः, तुलाराशेः अधिपतिः शुक्रः, वृश्चिकस्य अधिपतिः कुजः, एवं धनुराशेः अधिपतिः गुरुः, एवं मकरराशेः अधिपतिः शनिः, एवं कुम्भराशेः अधिपतिः शनिः, अपि च मीनराशेः अधिपतिः गुरुः। यथा पूर्वम् अत्र राशीनाम् अधिपतयः भवन्ति। भवन्तः दक्षिण उत्तर द्वयमपि कुण्डलीं दृष्टवन्तः। इदानीं
एकवारं समीक्षां कुर्मः वयं टिप्पणीं कुर्मः कस्य राशेः कः अधिपतिः इति आयान्तु वयम् एकां टिप्पणीं स्वीकुर्मः मित्राणि वयम् इदानीं टिप्पणीं पश्यामः अत्र मया उक्तं मेषवृश्चिकयोः कुजः अधिपतिः वृषभतुलयोः शुक्रः अधिपतिः मिथुनकन्ययोः बुधः अधिपतिः मीनधनोः गुरुः अधिपतिः एवं मकरकुम्भयोः शनिः अधिपतिः कर्कस्य चन्द्रः अधिपतिः सिंहस्य सूर्यः अधिपतिः भवन्तः एतत् अभ्यासं पुनः पुनः अभ्यासं कुर्वन्तु अद्य एतावता अलम् अग्रिमं भागं स्वीकृत्य श्वः पुनः आगच्छामि तावता धन्यवादः।